भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। उञ्चति इति सूत्रम् अभवत्। इदानीम् उञ्चति अभवत्, अनन्तरं रक्षति अभवत्, शब्ददर्दुरं करोति, एतदपि अभवत् इति मन्ये। सत्यं न? एवम् एवम्। पक्षिमत्स्यमृगाः मृगान् हन्ति इति अग्रिमं सूत्रम्। पक्षिमत्स्यमृगान् हन्ति इति द्विपदं सूत्रम्। पक्षिमत्स्यमृगान् हन्ति, विषयः हन्ति इत्यर्थे, यः हननं करोति, पक्षिणां हननं करोति, मत्स्यानां हननं करोति, मृगाणां हननं करोति, तादृशः। तत्र पर्यायाणां ग्रहणमपि भवति। पक्षी इति केवलं पक्षी इति स्वरूपस्य ग्रहणं नास्ति, स्वरूपग्रहणं नास्ति, अर्थात् पक्षी इति शब्दादिति नास्ति। सर्वशकुनी पक्षी इति पक्षिपर्यायवाचिनः, मत्स्यपर्यायवाचिनः, मृगपर्यायवाचिनः, सर्वेषामपि तत्र ग्रहणं भवति इत्यर्थः। पक्षिमत्स्यमृगान् हन्ति इत्यर्थे, परन्तु तत्र इति वार्तिकमस्ति, स्वरूपस्य विशेषाणां ग्रहणम् इत्युक्ते स्वरूपस्य पर्यायाणां विशेषाणां तत्र ग्रहणं भवति अस्मिन् अर्थे। तर्हि एवं भवति सूत्रार्थः, अस्मिन् अर्थे हरति हन्ति इत्यर्थे पक्ष्यादिशब्देभ्यः द्वितीयान्तेभ्यः ठक् इत्यर्थः। अस्मिन् इत्यर्थे तत्र एवमस्ति। किमस्ति तत्र पश्यतु, अस्मिन्नर्थे पक्ष्यादिशब्देभ्यः द्वितीयान्तेभ्यः ठक् इत्यर्थः। स्वरूपस्येति पक्षिमत्स्यमृगशब्दैः तत्तत्स्वरूपाणां तत्तत्पर्यायाणां तद्विशेषवाचिनाञ्च ग्रहणमित्यर्थः इति, तद्विशेषवाचिनाञ्च ग्रहणमित्यर्थः। तर्हि एवम् एतेषां सर्वेषां ग्रहणं भवति इत्यर्थः। तर्हि एवं वयं पश्यामः चेत्, कारणं तत्र पूर्वं रूपम् इति स्वरूपम् इति चेत् स्वरूपम् इत्येव भवति, अत्र तथा नास्ति। तत्र अर्थवाचकः, तेषां पर्यायशब्दानामपि भवति, परन्तु अत्र कश्चन एकः नियमः अस्ति। यदि मत्स्यशब्दस्य पर्यायस्य स्वीकरोति चेत् केवलं मीन इति पर्यायस्य एव ग्रहणं भवति, अन्येषां पर्यायाणां न भवति। तदपि एकं तत्र विशिष्टं भाष्यवाक्यमस्ति तत्र, मत्स्यपर्यायेषु मीनस्यैव, मत्स्यपर्यायेषु मीनस्यैव भाष्येष्टिः इति उक्तं, भाष्यकारम् अतमस्ति एतत्। यदा मत्स्यानां कृते अन्येपि शब्दाः सन्ति, झषः इत्यादि भिन्नभिन्नशब्दाः भवन्ति, तर्हि तेषां सर्वेषां प्रयोगे तथा न भवति इत्यर्थः एवम्। तर्हि मत्स्यशब्दस्य वैशिष्ट्यम्, अन्येषां शब्दानां तु पर्यायवाचकानां सर्वेषां ग्रहणं भवति,
मत्स्य शब्दस्य तु केवलं मत्स्य शब्दस्य भवति तस्य पर्याय मीन शब्दस्यापि भवति अन्येषां पर्यायाणां न भवति इति भाष्यमतं तर्हि भाष्यकारस्य मतानुसारं वयम् अग्रे गच्छामः पक्षिणः हन्ति इति पाक्षिकः पक्षिणः हन्ति इति पाक्षिकः पक्षिणः यदा यः पक्षी पक्षिणः हन्ति इति तर्हि पक्षिन् इति शब्दः पक्षिन् इति मूलशब्दः पक्षिन् इति शब्दात् केवलं तत्र तदेव पर्यायाणाम् इति न तद्विशेषाणामपि अस्ति स्वरूपस्य विशेषाणाम् इत्युक्ते यदा मयूरः मयूरः इति वस्तुतः पक्षिपर्यायः नास्ति पक्षिविशेषः अस्ति तर्हि तस्यापि ग्रहणं भवति इति आशयः तदेव तत्र वार्तिके स्वरूपस्य विशेषाणां ग्रहणम् इति स्वरूपस्य इति पर्यायाणामपि ग्रहणं भवति विशेषस्य अपि ग्रहणं भवति विशेषस्य इत्युक्ते एवमस्ति यदा मयूरः काकः इत्यादि इत्यादि शब्दाः भवन्ति ते वस्तुतः पक्षी इत्यस्य पर्यायशब्दाः न पक्षी इत्यस्य पर्यायशब्दः शकुनि इत्यादि भवति पक्षी शकुनि खगः एते सर्वे पक्षिपर्यायवाचकाः परन्तु मयूरः काकः इत्यादि शब्दाः तु पक्षिविशेषाः पक्षिविशेषशब्दाः तर्हि तेषां ग्रहणमपि तत्र भवति इत्यर्थः तद् तर्हि तदाधारेण अस्तु पक्षिन् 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 शब्दात् अत्र ठट् प्रत्ययः विधीयते तर्हि तत्र किं भवति पक्षिशब्दात् ठक् प्रत्ययः भवति पक्षिन् इति ठक् ठकारसिकादेशः पक्षिन् इक टिलोपः भवति नस्तद्धिते आदिवृद्धि भवति तर्हि टिलोपः भवति चेत् पक्ष इति भवति आदिवृद्धि भवति चेत् पाक्ष इति भवति पाक्ष इक पाक्षिक इति रूपं भवति पाक्षिक इति रूपं भवति तस्य पर्यायस्य एकम् उदाहरणं दत्तं शाकुनिकः शाकुनिकः इति शब्दः शाकुनिकः शाकुनिकः नाम कः अर्थः शकुनीन् हन्ति इति शाकुनिकः शकुनीन् हन्ति इति शाकुनिकः शकुनि इति पक्षपर्यायः तत्र शकुनि इति इकारान्तशब्दः ठक् प्रत्ययः शकुनि ठक् शकुनि इक आदिवृद्धि सर्वं समानं शाकुनिकः पक्षिविशेषवाचि तस्य उदाहरणमस्ति मायूरिकः मयूरशब्दात् निष्पद्यते अयं शब्दः मायूरिकः मायूरिकः इति शब्दः मयूरशब्दः मयूरं मयूरान् हन्ति स्पेशलिस्ट् अस्ति सः तत्र अन्य सर्वेषां पक्षिणां मारणं न भवति सः केवलं मयूरानेव हन्ति तर्हि मायूरिकः मायूरिकः मयूरः इति शब्दः मयूरशब्दात् ठक् प्रत्ययः आदिवृद्धि सर्वं समानं एकादेश इति सर्वं मायूरिकः इति शब्दः मात्सिकः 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 इत्युक्ते कः अर्थः मात्सिकः इत्युक्ते मत्स्यान् हन्ति इति मात्सिकः मत्स्यान् हन्ति इति मात्सिकः मात्सिकः समानमस्ति तत्र विशेषतया किमपि वक्तव्यं नास्ति समानप्रकारः पर्यायवाचि अस्ति तस्य तदस्माभिः पूर्वमुक्तं मत्स्यपर्यायः चेत् केवलं मीनशब्दस्यैव स्वीकारः भवति इति अन्येषां तु न भवति तर्हि तत्र मैनिकः इति रूपं भवति मैनिकः मीन इति शब्दः मीनशब्दात् ठक् प्रत्ययः आदिवृद्धि इक आदेशः मैनिकः
मीन विशेष से उदाहरण उक्तम शाकुलिकः शाकुली यदा शाकुली इति तत्र एकाश्चन मत्स्यस्य नाम अस्ति शाकुली इति शाकुली शाकुल इति स्यात् शकुल इति शब्दः अस्ति शकुल शकुल इति मत्स्यस्य यदा पक्षिषु मयूरः काकः इव मत्स्येषु कश्चन मत्स्य विशेषः किं शकुलः शकुलान् हन्ति तद्गुजु बहु वेगेन गच्छति तादृश कश्चन मत्स्य विशेषः वेगेन गच्छति तादृश कश्चन मत्स्य विशेषः अस्ति सः कश्चन धीवरः तान् मत्स्यान् एव हन्ति तर्हि तस्य मुख्य तत्र विषयः सः तर्हि तत्र किमस्ति शकुलान् हन्ति इति शाकुलिकः शाकुलिकः ठ प्रत्यये मृगान् हन्ति इति मार्गिकः मृगान् हन्ति इति मार्गिकः मृग मृगशब्दात् ठक् आदिवृद्धि मार्ग मार्ग इक यस्य इति चेति अकारलोपः मार्ग इक मार्गिकः आदिवृद्धि भवति मृ आदिवृद्धि मार्ग भवति मृ मार् मार्ग तर्हि तत्र मार्गिकः इति रूपं भवति मृगविशेषस्य अस्ति मृगविशेषस्य उदाहरणं तत्र हारिणिकः इति हारिणिक पर्यायवाची मृगस्य पर्यायः मृगस्य पर्यायः अस्ति हरिणः हिरण् इत्यर्थे हरिणशब्दः हरिणान् हन्ति हरिणशब्दः कः हरिणशब्दः किं भवति हरिणशब्दः मृगपर्यायवाची मृग इत्युक्ते मृग एव डियर् तद् तस्य डियर् इत्यस्य तत्र हरिण इति शब्दः समानार्थः पर्यायशब्दः तत्र हरिणशब्दात् ठक् प्रत्ययः भवति चेत् हारिणिक इति शब्दः भवति हारिणिक हरिणशब्दात् हारिणिक इति शब्दः मृगविशेषस्य अस्ति सारङ्ग सारङ्गमिति एक कश्चन प्रकारः यदा हरिणेषु हरिणेषु कश्चन प्रकारः अस्ति भिन्न तत्र सारङ्गः इति भवति सारङ्गः चित्रमृगः भिन्नभिन्नप्रकारः भवति तस्य अन्तः तत्र सारङ्गः सारङ्गः इत्यस्य सारङ्गः चित्रमृगः वस्तुतः सारङ्गः चित्रमृगः यत्र यत्र डोट् यदा स्पोटेड् यदा डोट्स् भवन्ति यस्य उपरि तद् वस्तुतः तादृशमृगः चित्रमृगः इत्युच्यते सारङ्गः सारङ्गा ठक् इति सारङ्गिकः सारङ्गा ठक् इति सारङ्गि अग्रे गच्छामः परिपन्धं च तिष्ठति इति परिपन्थं च तिष्ठति इति अग्रिमं सूत्रं परिपन्थं च तिष्ठति चकारग्रहणेन हन्ति इति अत्र अनुवर्तते तिष्ठति हन्ति इति अर्थद्वये तिष्ठति हन्ति च चकारग्रहणेन सूत्रे हन्ति इत्यर्थः अनुवर्तते हन्ति तत् द्वितीयान्तशब्दः द्वितीयान्तशब्देभ्यः इत्यर्थः ठक् तद्धिताः अन्यसर्वं समानम् अन्यसर्वं प्रत्ययप्रातिपदिकादिति सर्वं भवति परिपन्थशब्दात् परिपन्थमिति शब्दः परिपन्थशब्दस्य पन्थानं वर्जयित्वा व्याप्य परिपन्थः इत्यस्य यदा मार्गं त्यक्त्वा इति किञ्चित् पार्श्वे कुत्रापि यः तिष्ठति परिपन्थः परिपन्थम् इति यदा पन्थानं वर्जयित्वा व्याप्य अच्छा तर्हि सः एवमस्ति कश्चन यदा ओ ओ रैट् परिपन्थम् इत्युक्ते यदा चतुर्षु भागेषु आगत्य यदा कोऽपि गच्छति पथिकः मार्गे तर्हि तम् एवम् आगत्य
तं वर्णनं कृत्वा तस्य चौर्यं हननम् इत्यादिकं यः करोति तादृशः तत्र चतुर्षु भागेषु एवम् आगत्य सर्वतः इत्यर्थे परि इति तत्र उपसर्गः परि इति उपसर्गः परिगतः पन्थाः इति तत्र परिपन्थ इति शब्दः परिपथः इति भवति वस्तुतः पथिम् इति शब्दः भवति तत्र निपातनवशात् पथिम् इत्यस्य स्थाने निपातनात् पन्थ आदेशः भवति परिपन्थ इति अन्यथा वस्तुतः परिपथ इत्येव भवितव्यमस्ति पथिम् इति शब्दः अस्ति खलु तत्र एवं भवितुमर्हति परिपथः इति भवितुमर्हति परन्तु तत्र किं भवति तत्र पथिम् शब्दस्य स्थाने पन्थ आदेशस्य निपातनमस्ति निपातनमस्ति इति कृत्वा परिपन्थ इति शब्दः भवति परिपन्थ तर्हि पन्थानां वर्जे तर्हि सूत्रार्थं पश्यामः तत्र अस्मात् अस्मात् द्वितीयान्तात् तिष्ठति हन्ति च इत्यर्थे ठक् स्यात् अस्मात् इत्युक्ते परिपन्थम् इति शब्दात् इत्यर्थः परिपन्थशब्दात् अस्मात् इत्युक्ते परिपन्थशब्दात् परिपन्थशब्दात् द्वितीयान्तात् तिष्ठति हन्ति च इत्यर्थे ठक् स्यात् चोरः पारिपन्थिकः चोरः पारिपन्थिकः चोरः चोरः भवति पारिपन्थिकः यः पारिपन्थिकः पारिपन्थिकः इत्युक्ते इदानीम् अर्थः स्पष्टः दत्तः पन्थानं वर्जयित्वा व्याप्य वा तिष्ठति पारिपन्थिकः चोरः इति चोरः इति चोरः भवति सः मार्गे चोराः भवन्ति खलु बहवः तत् पुरातनकाले अधिकम् आसीत् इदानीं नास्ति इदानीं चोराः अपि अधिकं कष्टं न जनयन्ति गृहमागत्य चौर्यं कृत्वा गच्छन्ति अस्तु निपातनात् पन्थादेशः निपातनात् परिपन्थं हन्ति इति पारिपन्थिकः एकं रूपं पश्यामः वयं पन्थान् परिपथिन् ठक् परिपथिन् ठक् अस्ति मूलतः परन्तु तत्र पथिशब्दस्य स्थाने किं भवति पन्थ आदेशः भवति तर्हि परिपन्थ ठक् ठक् ठकः स्थाने इक आदेशः परिपन्थ इक यस्येति च इति अकारलोपः परिपन्थ इक आदिवृद्धि पारिपन्थिकः इति रूपं भवति पारिपन्थिकः पुरातनकाले पारिपन्थिकाः बहवः आसन् इदानीन्तनकाले बहु न्यूनमस्ति माधोत्तरपदपद किमस्ति माधोत्तरपद पदव्यनुपदं धावति इति तत्र के शब्दाः केचन शब्दाः भवन्ति किं किमस्ति तत्र माध उत्तरपद पदवी अनुपद एभ्यः द्वितीयान्तेभ्यः इत्यर्थः तत्र एवं पदच्छेदः पदच्छेदः नास्ति तत्र परन्तु तत्र अवगन्तव्यं यानि या समासः अस्ति खलु माध उत्तरपद पदवी अनुपदम् इति माध उत्तरपद पदव्यनुपदं धावति इति माध उत्तरपद पदव्यनुपदं धावति धावति इत्यर्थे धावति इत्यर्थे अस्ति इदानीं हन्ति समाप्तं हननानन्तरं धावनं धावति तर्हि माधोत्तरपद पदव्यनुपदं धावति इति धावति इत्यर्थे किं भवति अत्र अत्र किमपि न दत्तं मनोरमायाम् अस्ति अत्रापि ठक् प्रत्ययः अत्र अस्माकं ठक् अधिकारः एव चलति तद्वयं जानीमः प्राग्देव्यदीयष्ठक् इति तत्र तथापि एकवारं पश्यामः किमस्ति माधोत्तरपद
पदवी अनुपद येभ्यः द्वितीयान्तेभ्यः दावति इत्यर्थे ठक् स्यात्। माधः इत्युक्ते पन्था इत्यर्थः। माध शब्दस्य अर्थः अस्ति पन्था, मार्गः इत्यर्थः। माध माध इति मार्गः। माधः पन्था इति तत्र दत्तं। तर्हि सूत्र सूत्रार्थः स्पष्टः जातः। माध उत्तरपद पदवी अनुपद येभ्यः द्वितीयान्तेभ्यः धावति इत्यर्थे ठक् इत्यर्थः। तत्र माधपदं व्याजष्टे इति उक्तं। माधपदं व्याजष्टे इत्युक्ते तत्र माध इति शब्दस्य अर्थः उक्तः। किं माधपदस्य अर्थः नाम मार्गः इत्यर्थः। तर्हि एकमेकं पश्यामः। दण्डमाधं धावति, माध उत्तरपदं भवति इत्यर्थः। माध इति साक्षात् माधशब्दात् नास्ति, माधशब्दः उत्तरपदरूपेण भवति यत्र। यदा दण्डमाधः, दण्डमाधः इति दण्डाकारः माधः। दण्डाकारः माधः इत्युक्ते किं भवति? दण्डाकारः माधः इत्युक्ते स्ट्रैट् रोड्, सरलः मार्गः इति। दण्डाकारः इति दण्डाकारः माधः पन्थाः दण्डमाधः। दण्डमाधं धावति इति दाण्डमाधिकः। यत्र दण्डमार्गं धावति, दण्डमाधं धावति, यः दण्डमार्गः स्ट्रैट् रोड् अस्ति तत्र धावनं करोति, धावति सः दाण्डमाधिकः। यदा वयम् ओलिम्पिक्स् इत्यादिषु वयं पश्यामः, तत्र एकः यदा यदा द्विशतमीटर् वा भवतु, पञ्चशतक किलोमीटर् वा धावति, स्ट्रैट् धावति, सः दाण्डमाधिकः भवति। सः दण्डमाधं धावति सः, तर्हि दाण्डमाधिकः इति। माधं धावति इति दाण्डमाधिकः। तर्हि तदा अभवत् पादविकः इति शब्दः। पादविकः इति शब्दः भवति। पादविकः इत्युक्ते किं भवति? पदवीं धावति इति। पदवी इति पदवी इति मार्गः इत्यर्थः। पदवी इति पदवी अस्ति, भिन्नं मार्गः इत्यर्थः अपि पदवी इति शब्दः अस्ति। पदवीं धावति इति पादविकः, तद् भवन्तः जानन्ति। पदवीक पादविक समानं। पुनः अनुपदम्, अनुपदं धावति, अनुपदं धावति इत्युक्ते कस्यापि पृष्ठतः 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 यः धावति सः अनुपदं धावति, सः आनुपदिकः। यः अनुपदं, यः अनुपदं धावति सः आनुपदिकः, आनुपदिकः। मम एकः संशयः, अहम् एतावत् प्रश्नं पृष्ट्वापि केचन किमपि न वदन्ति इत्यर्थः, ते एतत् दूरवाणीं अथवा कम्प्यूटर् आन् कृत्वा स्थापयित्वा निद्रां कुर्वन्ति वा? एकदिनम् अहं सत्यम् अहम् आक्सिडेण्टलि वदामि, सर्वे वीडियो आन् कुर्वन्तु इति वदामि अहम्। अनन्तरम् अहम् एवम् अहम् इतः पूर्वमपि उक्तवान्, भवन्तः वीडियो आन् कृत्वा एव उपविशन्तु यावत् शक्यं, तर्हि अहम् अवगन्तुं शक्नोमि भवन्तः शृण्वन्ति वा न वा। अत्र द्वित्रिजनानां वीडियो दृश्यते प्रतिदिनम्, अन्येषां तु कदापि न दृश्यते। कविता दृश्यते, निरञ्जन प्रशान्ति, अनन्तरम् एवं सिमरन् इति, अन्येषां न दृश्यते एव कदापि भवतां मुखं। स्वाती सर्वदा किमपि वदति इति कृत्वा अहं जानामि सा अस्ति तत्र इति। अन्येषाम् इदानीं बहुवारं पृष्टवान् अहं, हा एषा स्वनाली किञ्चित् एवं हस्तं दर्शितवती, अस्तु तर्हि सापि तत्र अस्ति आनुपादिकः, रैट्। एकमपि सूत्रं द्रष्टुं शक्नुमः, आक्रन्दा ठञ्ञ, आक्रन्दा ठञ्ञ इति। यदा तत्र धावति इत्यर्थे अस्मात् ठञ्ञ स्यात् इति, आक्रन्दात् ठञ्ञ। आक्रन्दं नाम, आक्रन्दं नाम यत्र दुःखिनां रोदनस्थ